गत्वा सान्दीपनिमतचतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्यां गृहीत्वा पुत्रं नष्टं यमनिलयनादाहृतं दक्षिणार्थं दत्त्वा तस्मै निजपुरमगानादयन् पाञ्चजन्यम् कृत्वा पशुपशुदृश प्रेमभारप्रणुन्नाः कारुण्येन त्वमपि विवश प्राहिणोरुद्धवं तं किञ्चामुष्मै परमसुहृदे भक्तवर्यायतासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् तन्माहात्म्या प्रतिमपि शूनं गोकुलं प्राप्य सायं तद्वार्ताभिर्बहुसरमयामास नन्दं यशोदां प्रातर्दृष्ट्वा मणिमयरतं शङ्किताः पङ्कजाक्षः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्यासमीयुः दृष्ट्वा चैनं त्वदुपमलसद्वेषभूषाभिरामम् स्मृत्वा तव विलसितान्युच्चकैस्तानि तानि रुद्धालापा कथमपि पुनः गद्गदां वाचमूचुः सौजन्यादि निजपरविदाम् अप्यलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्धयेन पासौ कान्तो नगरसुदृशां हाहरेनातपायाः आश्लेषाणाममृतवपुषो हन्तते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तका वा रासक्रीडा लुलितललितं विश्लतत्केशपाशं मन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गं कारुण्याब्दे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादात् भुवनमदना त्वत्प्रिया स्वां विलेपुः एवं प्रायैर्विवशवचनैराकुला गोपिकास्ताः त्वत्सन्देशै प्रकृतिमनयत् सोतविज्ञानगर्भैः भूयस्ताभिर्मुदितमतिभिः त्वन्मयीभिर्वधूभिः तत्तद्वार्ता सरसमनयत् कानिचिद्वासराणीं तत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यम् तद्वार्तैव प्रसरति मित सैव चोत्स्वापलापाः चेष्टाप्रायस्त्वदनुकृतय त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयादुद्भवोऽयम् राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखि तत्प्रियो निर्जने माम् इत्थं वादैररमयदयं तत्प्रियामुत्पलाक्षीम् येष्यामिद्रागनुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वस्यादिति तव गिरा सोकरो निर्वतासाः एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौघ्नैः किमिह तपस गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलादुत्थवं तं
दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामयोघात् दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामयोघात् गत्वा